अभिवादये, अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। भारत-घानादेशयोः मध्ये चतुःसहमतिपत्रेषु जातं हस्ताक्षरणम्। घानादेशस्य राष्ट्रपतिम् उपराष्ट्रपतिं च सम्मिलितवान् प्रधानमन्त्री मोदी। द्विपक्षस्तरीय सहभागितां व्यापिनीं विधातुम् अभवत् सहमतिः। आतंकवाद विरुद्धे संघर्षे घानादेशस्य सहयोगाय आभारभावः तावत् प्रधानमन्त्रिणा प्रकटितः। प्रधानमन्त्री नरेन्द्र मोदी घानादेशस्य ऑफिस ऑफ द स्टार ऑफ द घाना इत्याख्येन प्रतिष्ठितपुरस्कारेण अभवत् सम्मानितः। अद्य घानादेशस्य संसदं सम्बोधयेत् प्रधानमन्त्री। भारतीय समुदायमपि सम्मिलेत् असौ। जुलाई मासस्य 21तमात् दिनाङ्कात् ऑगस्ट मासस्य 21तमं दिनाङ्कं यावत् संसदः प्रावृट् सत्रम् अनुष्ठितं स्यात्। राष्ट्रपतिपदासीनया द्रौपदी मुर्मु वर्यया प्रदत्ता एतदर्थं स्वीकृतिः। सत्रावधौ पारितानि स्युः महत्त्वपूर्ण विधेयकानि। अद्य प्रभृति अमरनाथ यात्रायाः जायते शुभारम्भः। बाल्टाल पहलगाम क्षेत्रीय मार्गम् अनुसृत्य पवित्र गुहां यावत् प्राप्नुयुः श्रद्धालवः। तीर्थयात्रिकेभ्यः सौविध्य सुरक्षा प्रापणार्थं विहिताः प्रबन्धाः। बर्मिंघम स्थलस्य एज्बेस्टन क्रीडाङ्गणे द्वितीय निकषस्पर्धायाः प्रथमदिवसावसाने भारतेन स्वीये प्रथमे पर्याये पञ्चक्रीडकाः पुरस्सरं 10,300 धावनाङ्काः अर्जिताः। भारतीय दलनायकः शुभमन गिल इत्यसौ 100 धावनाङ्कान् समर्ज्य क्रीडति। अथ वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी विदेशयात्राक्रमस्य प्रथमे चरणे घानादेशं सम्प्राप्तवान्, यत्र पारम्परिकरीत्या अथ श्लोकोच्चारपुरस्सरं तदीयं भव्यं स्वागतम् अभवत्। भारत-घानादेशयोः मिथः आहत्य 4 सहमतिपराणि ज्ञापनपत्राणि हस्ताक्षरितानि सन्ति। संस्कृतिक्षेत्रं सुदृढयितुं, प्रमुखक्षेत्रेषु द्विपक्षीयसहयोगसंवर्धनार्थं नियन्त्रकं विकसितुं, परस्परं व्यापारमानकीकरणार्थं गुणवत्तावर्धनार्थं अथ आयुर्वेदपुरस्करणार्थम् आयुष-घाना पारम्परिकचिकित्सासंस्थानयोः मिथः सहमतिज्ञापनपत्रेषु हस्ताक्षराणि अभवन्। संयुक्त वक्तव्यावधौ प्रधानमन्त्री उक्तवान्, उभयोः देशयोः द्विपक्षीय सहभागिता समग्रार्थिक सहभागितायाः स्वरूपेण स्वीकृतेः निर्णयः गृहीतः इति। आज राष्ट्रपति जी और मैंने हमारी द्विपक्षीय साझेदारी को कॉम्प्रिहेंसिव पार्टनरशिप का रूप देने का निर्णय लिया है। घाना के राष्ट्र निर्माण की यात्रा में भारत केवल एक सहयोगी नहीं बल्कि एक सहयात्री है। उभयोः देशयोः मिथः एतावता $300 परिमितं वाणिज्यम् अस्ति। अथ घानादेशे भारतीयसमवायानां 900 परियोजनासु $200 परिमितः निवेशः अस्ति। प्रधानमन्त्री तत्रैव उक्तवान्, आगामिषु 5 वर्षेषु पारस्परिकवाणिज्यं द्विगुणितं कर्तुम् उभौ देशौ सहमतौ स्तः। तत्रैव घानादेशस्य राष्ट्रपतिः जॉन महामा इत्यसौ उक्तवान् यत् आर्थिकगतिविधिवर्धनार्थम् उभौ देशौ निवेशव्यापारक्षेत्रसंवर्धनार्थं मिलित्वा कार्यं करिष्यतः।
पारम्परिकचिकित्साक्षेत्रे संस्कृतिक्षेत्रे च सहयोगः संवर्धेत इत्यपि असौ कथितवान्। प्रधानमंत्री मोदी अथ घानादेशस्य राष्ट्रपतिः प्रतिनिधिमण्डलस्तरीयां वार्ताम् अकुरुताम्। उभयोः देशयोः मिथः परस्परहितविषयिणी सहयोगविषयिणी च चर्चा अभवत्। प्रधानमंत्री नरेंद्र मोदी घानादेशस्य राष्ट्रपतिना जॉन दरामानी महामा इत्यनेन सह द्विपक्षीयं मेलनमपि विहितवान्। उभयोः नेत्रोः मिथः एतत् मेलनम् आक्रास्थिते जुबली हाउस इत्यत्र अभवत्। प्रधानमंत्री नरेंद्र मोदी घाना देशस्य उपराष्ट्रपतिना नाना जेन ओपोकू अंगेमांग इत्येताम् अपि सम्मिलितवान्। मेलनक्रमे नेत्रोः मिथः अनेकेषु महत्त्वपूर्णविषयेषु चर्चा अभवत्। सहैव परस्परं सहभागितां सहयोगं च दृढीकर्तुम् उभयोः वार्ता संवृत्ता। प्रधानमंत्री नरेंद्र मोदी घानादेशस्य ऑफिस ऑफ द स्टार ऑफ द घाना इत्यनेन प्रतिष्ठितेन राष्ट्रियपुरस्कारेण सम्मानितः जातः। राष्ट्रपतिः जॉन दरामानी महामा इत्यसौ एतं पुरस्कारं प्रधानमन्त्रिणे प्रदत्तवान्। प्रधानमन्त्री मोदी उक्तवान् यत् घानादेशेन प्रदत्तः एषः राष्ट्रियपुरस्कारः मत्कृते गर्वसम्मानयोः विषयः अस्ति। असौ पुरस्कारम् एतं भारतीययुवभ्यः अथ देशयोः ऐतिहासिकसम्बन्धेभ्यः समर्पितवान्। जुलै मासस्य 21तमात् दिनाङ्कात् ऑगस्ट मासस्य 21तमं दिनाङ्कं यावत् संसदः प्रावृट्सत्रम् अनुष्ठितं स्यात्। राष्ट्रपतिपदासीनया द्रौपदी मुर्मुवर्यया एतदर्थं स्वीकृतिः प्रदत्ता अस्ति। स्वतन्त्रतादिवससमारोहकारणात् ऑगस्ट मासस्य 13-14 दिनाङ्कयोः संसदि उपवेशनं न भविष्यति। प्रावृट्सत्रावधौ तावत् अनेक महत्त्वपूर्णविधेयकानि पारितानि भवेयुः। नेपाल देशस्य राजधान्याम् अनुष्ठिते 19 विश्वसंस्कृतसम्मेलने वैदेशिकानां प्रतिभागिता विशिष्य दृष्टिङ्गता। तत्र चीनदेशवास्तव्याः छात्राः अपि संस्कृतप्रेम प्रदर्शनपराः आलक्षिताः। नमो नमः, अहं जी अस्मि। अहं संस्कृतं भाषा पठामि। अहं चीनात् आगच्छामि। ईदृशीम् एव चीनदेशस्य अन्यया छात्रया सह संवादं साधितवान् अस्माकं सहयोगी डॉक्टर नारायणदत्तमिश्रः। पश्यन्तु तावत्। चीनदेशवास्तव्या छात्रा या शोधकार्यं करोति पेकिंग विश्वविद्यालये एमी यंग इत्यभिधेया सा अद्य मया सह अत्र उपस्थिता अस्ति। तया सह एव संवादं साधयामः। नमो नमः। भवत्याः नाम एमी यंग इति अस्ति। किमपि भारतीयं नाम वा? अस्ति मम नाम एमी यंग। मम पुनर्मम संस्कृतनाम यशोधरा। यशोधरा। अस्तु। अत्र आगत्य कः अनुभवः? I come here to share my thesis in my for my graduate study, which is a Vastu Shastra called Devyamata or Nishvasa Mahatantra Pratishta Tantre, which designates those temple forms in the western part of India, India subcontinent. Yeah. Okay. And along with me, there are like 10 other Chinese scholars, my colleagues or professors, coming not only from China but also from abroad. वस्तुतः संस्कृतं प्रति सर्वप्रथमं रुचिः कथम् आगता भवदीय मनसि? When I was 17, I was studying in Chongqing Foreign Language School, where there's a policy for those students. Some students could be selected to study a foreign language as their major, and I was selected too. And in the list, I saw like English, German, Russian, etc. And then I saw Sanskrit. Like I saw an old friend coming from my adolescence. So I discussed with my family and we said, okay, that's it. प्रथमः ग्रन्थः संस्कृतस्य कः भवत्या अधीतः? Meghaduta from Kalidasa, and also some Buddhist literatures like the Prajnaparamita Sutra and Bhagavad-gita in Bali as well. संस्कृतस्य स्थितिं चीनदेशे इदानीं कथमस्ति?
Like in Peking University, not only in foreign language school, but also in the Department of Philosophy and Religious Study, and in the Department of Chinese Study, because people compare the ancient Chinese with Sanskrit together to do some academic researches. And also in Shanghai, in Fudan University and Shanghai Transportation University, and also in Zhejiang University and Xizang University, lots of people compare the ancient Tibetan, ancient Chinese with Sanskrit together. तर्हि एषा आसीत् एमि यङ्ग् इत्येषा यस्याः संस्कृतं नाम यशोधरा इति तावत् एतया ज्ञापितं यत् चीनदेशे कथं व्यापकः संस्कृतप्रसारः न केवलं भाषादृष्ट्या अपि तु वस्तुतः ज्ञानदृष्ट्या विद्यादृष्ट्या अस्ति इति तावदहं छायाङ्कनकारेण नवीनकुमारेण सह नारायणदत्तमिश्रः काठमाण्डूनगरतः DD न्यूस् इत्येतदर्थम्। अचिरादेव साहित्य अकादम्याः संस्कृतवर्गे पुरस्कारं विजितवती श्रुतिकानिट्करः विश्वसंस्कृतसम्मेलने महिलावाक्यार्थसभा कविगोष्ठ्यादिषु सहभागं विधाय स्वप्रतिभां प्रदर्शितवती। तया सह अपि अस्माकं सहयोगी डॉक्टर नारायणदत्तमिश्रः संवादं साधितवान्। पश्यन्तु लघुसंवादविशेषम् एतम्। विश्व संस्कृत सम्मेलने महिलानामपि अत्र विशिष्टं स्थानं दृश्यमानमस्ति। तावत् तासु एव महिलासु नाम युवतीषु एका विशिष्टा तत्र विदुषी यस्याः नाम श्रुतिकानिट्कर् इति अस्ति। पूर्वं विज्ञापयतु यत् महिलावाक्यार्थसभायां भवत्याः विषयः कः आसीत् प्रतिपादनस्य? महिलावाक्यार्थसभा अधुना सद्यः एव सम्पन्ना। मम विषयः आसीत् ब्रह्मजिज्ञासायाः माहात्म्यं। श्रीशङ्कराचार्याणां मतानुसारेण ब्रह्मजिज्ञासा कथं भवति, तस्याः किं माहात्म्यमस्ति, तद् मया तत्र प्रतिपादितमस्ति। एवं भवती तु साहित्य अकादमी पुरस्कारमपि पूर्वं तत्र जितवती। किमपि नूतनं काव्यम् इदानीं लिखितवती वा? सद्यः एव एकं महाकाव्यं पूरितमस्ति, लिखितमस्ति। तस्य नाम प्रेमबन्धनम् इति कादम्बरी काव्यमस्ति बाणभट्टस्य। तत्र पुण्डरीकमहाश्वेतयोः प्रेमकथा वर्तते, तदनुसारी एतत् महाकाव्यं वर्तते। महाकाव्यलक्षणं सम्पूर्णम् इति। अस्तु। अथ अन्यः अपि प्रश्नः, महाभारतसम्बद्धमपि विशिष्टं नाम काव्यं तु न, तथा काव्यकर्म किमपि कृतं भवत्या यथा अहं जानामि। तस्य नाम पर्वणाम् आधारं स्वीकृत्य वैशिष्ट्यं स्वीकृत्य नाम तत् कर्म, तस्य नाम प्रणयनोद्देश्यविषये विज्ञापयति? आम्, महाभारतपर्वसूचीस्तोत्रम् इत्याख्यं स्तोत्रं मया लिखितमासीत्। तत्र महाभारते 18 पर्वाणि सन्ति, परन्तु सर्वेपि तेषां नामानि अपि न जानन्ति। परन्तु तेषां नाम तत्र च संक्षेपेण किं प्रतिपादितमस्ति तस्मिन् पर्वणि तत्सर्वं मया एकैकं श्लोकं स्वीकृत्य शार्दूलविक्रीडितेन रचितमस्ति। अतः 18 श्लोकमयं, पुनश्च प्रथमः श्लोकः यथा एकश्लोकी महाभारतं वर्तते, तथा प्रथमः श्लोकः केवलं महाभारतस्य सम्पूर्णां कथां, न केवलं पूर्वकथाम् अथवा रणकथां, परन्तु उत्तरकथामपि तत्सर्वम् एकीकृत्य प्रथमः श्लोकः अस्ति। अन्ये च सर्वे श्लोकाः प्रति पर्व किं का कथा अस्ति तत्सर्वं कथयन्ति। तादृशमेतत् श्रीमहाभारतपर्वसूचीस्तोत्रमिति। बहु सम्यक्, तावत् धन्यवादाः तत्र वार्तार्थं संवादार्थं। तर्हि एषा आसीत् श्रुतिः कानिट्करः, या महिला वाक्यार्थसभायाम् अपि तत्र स्वभागम् अत्र प्रतिपादितवती। स्वविशिष्टं काव्यं, विशिष्टं स्वकाव्यादिलक्षणपुरस्सरं स्वविशिष्टं प्रतिपादनीयं यत् तथ्यमस्ति सर्वं प्रतिपादितवती। अहं तावत् दृश्याङ्कनकारेण नवीनकुमारेण सह नारायणदत्तमिश्रः, DD न्यूस् इत्येतदर्थम्। भारतीयं क्रिकेट् दलम् इंग्लैंड दलं च द्वितीयनिकषस्पर्धानुगुणं बर्मिंघम स्थलस्य एस्बेस्टन् क्रीडाङ्गणे सम्मुखे स्तः। यः एतस्याः निकषस्पर्धायाः प्रथमदिवसावसाने भारतेन स्वीये प्रथमे चरणे तत्र इंग्लैंड दलं विरुध्य तत्र स्पर्धा तत्र जायमाना अस्ति। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।